दुर्गः जातवेदसिन्धुन्ननावङ्कुलादिपर्षि अग्ने अत्रिवन् मनसा गृणानो अस्माकं पूर्वविष्टात्तनूनाः गृणाजितगन्धहमानमुग्रमग्निगुं कुवेम परमार्थदस्तात् शरदति दुर्गाणि विश्वा शान्तेवो अतिदुरितात्यग्निः रत्नोषिकमेन्यो मद्वरेषु सनाक्षमोदातव्यश्च षष्ठी वाचा आग्ने तनुवं विप्रयस्वास्मभ्यञ्चान्यं भगमायजस्व प्रजुष्टमयुरो द्विषिक्तं तवे शरेम नाकस्य पुष्यमभि सारो वैश्वरीं लोकहितायन्ताम् ॐ नारायणाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गः स्थापयति मन्त्रं पवित्रं सद्यो जाताय वदामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः वायुदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कलाय नमः कलविकरणाय नमो कलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्यो तघोरेभ्यो घोरघोरनरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदाशिवो प्रजाभ्यः परिपालयन्तां न्यायेन नार्येण मयि मनीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो